अस्तु सुप्रभातं। तर्हि आरम्भं कुर्मः। महोदय। ॐ सच्चिदानन्दरूपाय नमोऽस्तु परमात्मने ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये ध्येयं सदा परिभवग्नमभीष्टदोहम् तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। अस्ति स्वस्तरुणीकराग्रविगलत्कल्पप्रसूनप्लुतं वस्तु प्रस्तुतवेणुनादलहरिं निर्वाणनिर्व्याकुलम्। नमः सर्वेभ्यः सर्वाभ्यश्च। यथा भवन्तः जानन्ति, कृपया मध्ये मध्ये नमो नमः एतत् सर्वमपि मास्तु। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन सञ्चालितायाः ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन सञ्चालितानां सद्यस्क भाषा शिक्षण कक्षाणां माध्यमेन उत्तर प्रदेश संस्कृत संस्थानस्य बौद्धिक सत्रं समाचर्यते, यस्य अन्तर्गतम् एतद् विद्वद् व्याख्यानं समायोजितं वर्तते। तत्र परम सौभाग्येन अस्माकं मध्ये समागताः वर्तन्ते अमेरिकादेशस्थः श्रीमान् कुशाग्रनिकेत महोदयाः। एते महोदयाः न केवलं एतेषां महोदयानां न केवलं संस्कृते एव अपि तु नाम संस्कृतं तु अनन्तरं ततः पूर्वम् इत्युक्ते भिन्न वर्गीयाः नाम एते अर्थशास्त्रिणः सन्ति, प्रबन्धनविशेषज्ञाः सन्ति, एकस्मिन् तत्र कम्पनी मध्ये तत्र कार्यरताः सन्ति। नाम भिन्न एतेषां महोदयानां परिवेशः भिन्न प्रकारेण अपि अस्ति, तथापि महोदयस्य रुचिः अभिरुचिः तथा च महोदयस्य काव्यक्षमता एतावदस्ति यत् संस्कृतज्ञाः अपि तावत् कर्तुं न शक्नुवन्ति। तु महोदयानां महत् अस्ति सौभाग्यम् अस्माकं यत् एते महोदयाः अस्माकं मध्ये समुपस्थिताः वर्तन्ते। एतेषां महोदयानाम् अहं हार्दिकं स्वागतम् अभिनन्दनं च करोमि। तत्रैव भवन्तः अत्रोपस्थिताः तत्रोपस्थिताः आन्लैन् माध्यमेन ये पश्यन्तः सन्ति, यूट्यूब् माध्यमेन अथवा अत्र ये उपस्थिताः भवद्भ्यः सर्वेभ्यः अपि अहं स्वागतं करोमि। अस्य कार्यक्रमस्य प्रेरणादायकाः प्रेरणास्रोताः मान्यनिदेशक महोदयाः, समग्र संभाषण योजनायाः पर्यवेक्षणं यः करोति पर्यवेक्षिका महोदया श्रीमती चंद्रकला शाक्या महोदया, तथा च यस्य नेतृत्वे प्रशिक्षणम् इदं प्रचलति तादृशः सुधीष्टकुमार मिश्र महोदयाः, प्रशिक्षण समन्वयने कक्षा प्रबन्धने च निरन्तरं तत्पराः वर्तन्ते श्रीमन्तः धीरज मैथाणी महोदयाः, तथा च नाम राधा शर्मा महोदया, दिव्यरञ्जन महोदयाः। सर्वेभ्यः अपि अहं हार्दिकं स्वागतम् अभिनन्दनं च करोमि। सम्प्रति कालः समागतः अस्ति वर्तते यत् अस्य कार्यक्रमस्य औपचारिकरूपेण आरम्भः भवेत्। तदर्थम् अहं सरस्वती वन्दनां कर्तुं सरोज बाला महोदयां निवेदयामि यत् कृपया आगत्य सरस्वती वन्दनां करोतु इति। सरोज बाला महोदय। सर्वेभ्यो नमो नमः। मम सौभाग्यम् अस्ति भवतां सर्वेषां सम्मुखे उपस्थिता अवसरः प्राप्तवती। मूलतः अहं हरियाणा प्रान्ततः अस्मि। सरस्वती वन्दना गायामि। रवि रुद्र पिता
विष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं मुनि वृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम् शशि शुद्ध सुधा हिमधामयुतं शरदाम्बर बिम्ब समानकरम् बहुरत्न मनोहर कान्तियुतं तव नौमि सरस्वती पादयुगम् कनकाब्ज विभूषित भीतियुतं भव भाव विभावित भिन्न पदं प्रभु चित्त समाहित साधु पदं तव नौमि सरस्वती पादयुगम् मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्न पदं परिपूरित विश्वमनेक भवं तव नौमि सरस्वती पादयुगम् सुरमौलिमणिद्युति शुभ्रकरं विषयादिमहाभयवर्णहरं निज कान्ति विलायित चन्द्र शिवं तव नौमि सरस्वती पादयुगम् भवसागर भञ्जन भीतिनुतं प्रतिपादित सन्ततिकारमिदं विमलादिक शुद्ध विशुद्ध पदं तव नौमि सरस्वती पादयुगम् परिपूर्ण मनोरथ धाम निधिं परमार्थ विचार विवेक विधिं सूर्योषित सेवित पाद तमं तव नौमि सरस्वती पादयुगम् गुणनैक कुल स्थिति भीति पदं गुण गौरव गर्वित सत्य पदम् कमलोदर कोमल पाद तलं तव नौमि सरस्वती पादयुगम् रविरुद्र पितामह विष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं मुनि वृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम्। धन्यवाद महोदय। शोभनम् उत्तमं सम्यक् प्रकारेण भवती सरस्वती वन्दनां कृतवती इति सरस्वती वन्दनां कृतवत्यै भवत्यै बहुशः धन्यवादाः। सम्प्रति संस्थानस्य संस्थानगीतिकां प्रस्तौतुम् अहं कुन्दशोभा महोदयां निवेदयामि यत् कृपया संस्थानगीतिकां प्रस्तौतु इति। कुन्दशोभा महोदया। कुन्दशोभा महोदया अस्ति? नमो नमः महोदय। सर्वेभ्यः नमो नमः। सुप्रभातं च। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपुनमरं निजसंस्कृतिं जनमोहिनी संवर्धयत् कविकुलकलम् श्रुतिसारभारविचारहारं ग्राहयत्
प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेत चारहारम् वर्धयत् कविकुलकलं वसुधादिकविकमनीयरचना सारकं गुणिमन्दिरम् विकालिदासकलाकलापं दर्शयत् कविसंश्रितं संस्थानमेतज्जयतु भुवि हारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं प्राकृतकवित्वविकासकं मृदु पालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनमलौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं योगप्रयोगपुरोहितादिसुराष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषामृतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकवि गुणशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषितसंस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् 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 धन्यवादः। धन्यवादाः महोदये। भवती बहु सम्यक् प्रकारेण संस्थानगीतिकां सुमधुरकण्ठेन श्रावितवती। भवतीभ्यः बहव्यः धन्यवादाः। सम्प्रति कालः समागतः वर्तते अस्माकं मुख्यातिथीनां स्वागतं कर्तुं, यतोहि न खलु वयः तेजसां समीहते इति
उक्तिरस्ति। तादृशाः अस्माकम् एते मुख्यातिथयः वर्तन्ते ये न अल्पवयसि एव संस्कृतजगति इत्युक्ते नाम विदेशे अपि भवन्ति तथापि संस्कृते एवं रुचिः अस्ति महोदयानां यत् सततरूपेण महोदयाः इदानीं महोदयस्य ग्रन्थत्रयम् आगच्छति, शीघ्रमेव प्रकाश्यमानः अस्ति तु काव्यग्रन्थाः, इतोपि नाम श्रीकृष्णनीतिसारः इत्यादिकं तु एतादृशानां महोदयानां स्वागतं कर्तुम् अस्माकं संस्थानस्य वरिष्ठप्रशिक्षकाः वर्तन्ते डॉक्टर दिवाकर मिश्र महोदयाः, ये सदैव संस्कृतस्य प्रचारप्रसारे निरताः भवन्ति। महोदयान् निवेदयामि कृपया अतिथीनां स्वागतं, संस्थानस्य वृत्तकथनं तथा च अतिथिपरिचयं, स्वागतभाषणं, वृत्तकथनं च कुर्वन्तु श्रीमन्तः दिवाकर मिश्र महोदयाः। अस्तु महोदय, मम ध्वनिः श्रूयते? ओम्। अस्तु, सर्वेभ्यः नमो नमः। नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन एतत् बौद्धिक सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं महत् सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन्मध्ये समागताः सन्ति। एते महोदयाः अमेरिका देशस्थः न्यूयार्क नगरतः परम विद्वांसः, अर्थशास्त्रज्ञः, महान् कविः, प्रबंधन आदि विशेषज्ञः श्रीमन्तः श्री कुशाग्र अनिकेत महोदयानां सवाक् पुष्पगुच्छैः हार्दं हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्रस्य प्रेरणादायकानां अस्मत् संरक्षकाणां मान्य निदेशकानां विनय श्रीवास्तव महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः पर्यवेक्षकं करोति तादृश योजना सर्वेक्षिकायाः डॉक्टर चंद्रकला साक्या महोदयायाः हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पद्यते प्रशिक्षण प्रमुखानां श्री सुधेश कुमार मिश्र महाभागानामपि हार्दं स्वागतम् अभिनन्दनं च करोमि। योजना समन्वये, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरन्तरं निरतानां प्रशिक्षण समन्वयकानां श्री धीरज मैथाड़ी महोदयानां, सुश्री राधा शर्मा महोदयायाः, श्री दिव्यरंजन महोदयानाम् इति एतेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्र संचालने सहकृतवतां श्रीमती पूजा वाजपेयी महोदयायाः तथा च अस्माकं परम सहयोगी गोपालकृष्ण महोदयानामपि स्वागतम् अभिनन्दनं
करोमि। कार्यक्रमे मङ्गलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये करिष्यन्ति तेषां प्रशिक्षुणाम् अन्येषाम् उपस्थितानां योजनायाः अस्य प्राणभूतानां शिक्षार्थिनां तथा अन्य सामाजिकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। सादरम् इदानीम् उत्तरप्रदेश संस्कृत संस्थानेन विविध कार्यक्रमाः प्रचलन्ति। यथा त्रैमासिक योग प्रशिक्षणम्, पौरोहित्य प्रशिक्षणम्, वास्तुशास्त्र ज्योतिष प्रशिक्षणम्, गृहे गृहे संस्कृति योजना, अस्माकम् ऑनलाइन प्रशिक्षण योजनाः तथा च समय समय संस्कृत विद्वांसानां सम्माननं पुरस्कारम् एवं सिविल सर्विसेज इत्युक्ते सिद्धता निमित्तम् IAS अथवा PCS संस्कृत अवलम्ब्य ये अभ्यर्थिनः सिद्धतां कुर्वन्तः सन्ति तेषां कृते अपि निःशुल्क पाठ्यक्रमः पाठ्यते तथा तेषां कृते छात्रवृत्ति अपि व्यवस्था कृता अस्ति। संस्कृत छात्राणां शिक्षकाणां कृते अपि प्रशिक्षणं पुनः तेषां कृते अपि प्रोत्साहन दानाय भिन्न भिन्न योजनाः प्रचलन्ति इति। सादरं तावत् अभिनन्दनानि वन्दनानि धन्यवाद वचनानि च भवतां सर्वेषां कृते धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः श्रीमन्तः दिवाकरमिश्रमहाभागाः। सम्यक् प्रकारेण भवन्तः अतिथीनां स्वागतं वृत्तकथनं च प्रस्तुतवन्तः संस्थानस्य यत् न केवलम् ऑनलाइन संस्कृत संभाषण योजना चलति अपि तु ऑफलाइन माध्यमेन अपि गृहे गृहे संस्कृतं योजना, पौरोहित्य प्रशिक्षण कर्म, ज्योतिष प्रशिक्षणं तथा च योग प्रशिक्षणम् एवमेव बहव्यः योजनाः सन्ति संस्थानेन या एतासां योजनानां सञ्चालनं भवति। सम्प्रति कालः समागतः वर्तते यत् ये अस्माकं प्रशिक्षकाः सन्ति ये संस्कृतं पठन्ति यत्र केवलं 20 दिवसेषु एव केवलं 1 घण्टां पठित्वा तेषां भाषायां कथां विकासः अभवत् इति ज्ञातुम् अहम् अनुभवकथनं वक्तुं रेणुकापल्लीचा महोदयां निवेदयामि यत् कृपया स्वस्य अनुभवकथनं करोतु यत् अस्तु रेणुका महोदय। सर्वेभ्यः सुप्रभातम्। मम नाम रेणुकापल्लीचा अस्ति। अधुना एव अहम् उत्तरप्रदेशसंस्थानेन संस्कृतवर्गे सम्मिलितः अस्मि। यदा अहं प्रारम्भे आरब्धवान् तदा अहम् आशङ्कितः आसम् यत् अहं तस्य सामना कर्तुं शक्नोमि वा न वा इति। अस्याः आशङ्कायाः कारणम् आसीत् यत् अहं विद्यालये दिनेषु संस्कृतशिक्षणं त्यक्तवान् यतः अहं तत्सहितुं न शक्नोमि। यद्यपि मया एकवारं प्रयत्नः कर्तुं निश्चितम्। अहं स्वं सौभाग्यशालीं मन्ये यत् संस्कृतभाषायाः विषये अपारं ज्ञानं विद्यमानेन दिवाकर गुरुजिना अहं पाठितः अस्मि। अतः संस्कृत किमर्थं शिक्षेत्? अनेकानि कारणानि सन्ति। प्रथमः ज्ञानपुस्तकालयः। प्राचीनसंस्कृतभाषायां मानव समाजस्य विश्वस्य च विषये प्रचुराणि सूचनाः सन्ति। द्वितीयं स्वास्थ्यलाभाः। ज्ञानप्राप्तेः
अतिरिक्तं संस्कृतभाषा स्वास्थ्यलाभान् अपि दातुं शक्नोति। तृतीयां साहित्यस्य वास्तविकं चित्रम्। संस्कृतेन अत्यन्त विस्तृत साहित्यस्य रोचकं चित्रं प्रस्तुतं भवति। अस्मिन् छात्राणां परिचयः विशालमहाकाव्यैः, गहनशास्त्रैः, विस्तृतैः पौराणिककथैः, सुन्दरकाव्यैः, अन्यैः च बहुभिः सह भवति। चतुर्थः सर्वभाषा माता। हिंदी, मराठी, मलयालम, तमिल, तेलुगु, पंजाबी इत्यादीनि बहूनि भारतीयभाषाणां मूलं संस्कृते एव अस्ति। अतः अहं यथाशक्ति संस्कृतभाषां शिक्षितुं स्वयात्राम् अग्रे सारयितुम् इच्छामि। लखनऊ संस्थानम् आभारः तथा च दिवाकर गुरुजी इत्येषु बहु आभारः यत् तेन मम वचनं मम विचारान् प्रकटयितुं च एते मञ्चं दत्तम्। धन्यवादाः रेणुका महोदय। भवती सम्यक् प्रकारेण यत् स्वानुभवमस्ति सम्यक् प्रकारेण भवती उक्तवती। सम्प्रति इतोपि एकम् अनुभवकथनं वक्तुम् अहं विष्णुमहोदयं निवेदयामि यत् कृपया स्वस्य अनुभवकथनं करोतु इति। विष्णुमहोदयः। जी महोदय। सर्वेभ्यां नमो नमः। मम नाम विष्णु दांगी। अहं मध्यप्रदेशस्य राजगढ़ मण्डलस्य जिरापुर नगरस्य निवासी अस्मि। अस्या संस्कृत शिक्षण योजनाया विषये अहं फेसबुक द्वारा ज्ञातवान्। एतादृशी उत्तम योजना संपूर्ण भारते संस्कृत भाषाया विस्तारं करिष्यति। संस्कृत विषये जनानां रुचि अपि वर्धयिष्यति। वैदिक धर्म संबद्धानि सर्वाणि शास्त्राणि संस्कृतेन एवं लिखितानि। अतः संस्कृत शिक्षेण अस्माकं वैदिक शास्त्राणां पठनेन साहाय्यं भविष्यति। तथा च वयं तानि शास्त्राणां ज्ञानम् अस्माकम् आगामिनां पीढीनां कृते प्रदातुं समर्थाः भविष्यामः। तथा च अस्माकम् आगामिषाणां पीढीनां संस्कृतं करिष्यामः समर्थः भविष्यति। अद्यत्वे यथा सर्वत्र आङ्ग्ल विद्याया उद्घाटिता सन्ति तथैव संस्कृत विद्यालयानाम् उद्घाटनम् अति महत्वपूर्ण अस्ति। ये भारतीया स्वधर्मेण मूल्ये च सम्बद्धा भवेयुः। संस्कृत विषये जनानां उत्तर प्रदेश संस्कृत संस्थानं लखनऊ उत्तर प्रदेश सर्वकारस्य च एषा योजना अतीव लाभप्रदा प्राप्त अस्ति। तथा च जनान् संस्कृत भाषाया स पुनः संयोजयितुं अद्भुता योजना अस्ति। संस्थायाः नियमित रूपेण ऑनलाइन कक्षा क्रियन्ते यत्र अस्माकम् अभ्यासः संस्कृत व्याख्यातम् अस्माकम् आदरणीय गुरूणां व्याख्यानन्तरं सर्वेषां छात्राणां तस्य अभ्यासः क्रियते। आदरणीय आचार्यवर्यः सर्वान् शिष्यान् वाक्यानि अवगन्तुं वक्तुं च याचते येन शिष्याणां संस्कृत वाक् समुचितं भवेत्। आचार्यवर्यः यथाशक्ति संस्कृत वाक्यानां प्रयोगं करोति येन छात्राणां मनोबलं वर्धते इति गुरुः। अस्तु, धन्यवादाः विष्णु डांगी महोदयः। सम्यक् प्रकारेण अनुभवकथनं तु एवमेव भवति। आरम्भकाले तु दोषः भवति एव, किञ्चित् ममापि भवति स्म, न इदानीमपि भवति, किन्तु वयं निरन्तरं सततरूपेण यदा भाषाभ्यासं कुर्मः तदा सम्यक् अभ्यासः भवति। तत्र भवति अपि यत् अल्पविद्या भयङ्करी, अल्पविद्या न भवेत्, तदर्थं सततरूपेण निरन्तरं प्रयासस्य आवश्यकता भवति। इदानीम् अनुभवकथनद्वयं श्रुत्वा वयं किञ्चित् एकं गीतं शृणुमः। गीतं गातुम् अहं निवेदयामि।
पूनम त्रिपाठी महोदयां कृपया आगत्य गीतं श्रावयतु इति। कृपया एकं निवेदनम् इतोपि, यदि शक्यते चेत् भवन्तः वदनसमये स्वस्य वीडियो उद्घाटयन्तु। पूनम डांगी महोदया, पूनम महोदया, पूनम त्रिपाठी महोदया अस्ति? अस्तु, तर्हि अहम् अग्रिमे निवेदयामि यत् अनुभवकथनं वक्तुम् अनन्या श्रीवास्तवा, बहराइच उत्तर प्रदेशतः अनन्या श्रीवास्तवा महोदया कृपया स्वस्य अनुभवकथनं प्रस्तौतु इति। नमो नमः सर्वेभ्यः। मम नाम अनन्या श्रीवास्तव। अद्य अहम् अस्याः कक्षायाः स्वस्य अनुभवं वदिष्यामि। सर्वप्रथमं तु महोदयाय कोटिशः धन्यवादाः, यतोहि अहम् अद्य यत्किमपि वदन् अस्मि तेनैव कारणेन समर्थः अस्मि। पूर्वं यदा अहं 12शी कक्षायां उत्तीर्ण कृत्वा स्नातकोत्तरे प्रवेशं प्राप्तवती, तदा अहं संस्कृतं मुख्यविषयरूपेण चिन्तितवती। परन्तु अहं तदा कस्यापि सार्धं संस्कृतेन वार्तालापं कर्तुं समर्था नासम्। मनसि चिन्ता अपि भवति यत् अहं नीतवती, परन्तु जानामि एव न कथं किं करोमि यत् वक्तुं समर्था भवामि। तदा एकस्मिन् दिने मम पार्श्वे विद्यालयस्य समूहमध्ये एका ऑनलाइन संस्कृत सम्भाषणस्य निःशुल्क लिंक आगतः। तत्र अहं पञ्जीयनं कृतवती। तत्पश्चात् सम्भाषणस्य कक्षां कुर्वन् प्रारब्धवती। तत्र एका उत्तमा शिक्षिका डॉक्टर गोपालकृष्ण मिश्रा महोदया प्राप्तवती। एषा महोदया संस्कृतं बहु रुचिपूर्वकं पाठयति। आरम्भे तु बुद्धौ किमपि न आगच्छति, परन्तु दिनद्वयम् एवं जातम् अनन्तरं मह्यं शनैः शनैः सर्वम् अवगमनम् अभवत्। तदा अहम् इति कक्षां प्रतिदिनं कुर्वन् निश्चयं कृतवती। इदानीम् अहं स्वस्य गृहे भगिन्या सह भ्राता सह संस्कृतेन एव वार्तालापं करोमि, तथा च प्रसन्नता अनुभवामि। अधुना मम मनसि इति भयः गतः यदहं कथं वदामि। अहं तु सम्प्रति संस्कृतगीतं, हास्यकणिकावार्तां सर्वं संस्कृतेनैव पठन् आरब्धवती, येन मम इतोपि अभ्यासः भवतु। महोदय मम अवसरं दत्तवान्, तस्य कृते महोदयस्य पुनरेकवारं बहुशः धन्यवादः। नमो नमः सर्वेभ्यः, धन्यवादः। धन्यवादः अनन्या महोदय, भवती संक्षेपेणैव यत्किमपि अस्ति सर्वमपि सम्यक् प्रकारेण उक्तवती, अतः पुनश्च भवत्याः धन्यवादाः। सम्प्रति अग्रिमे कार्यक्रमे अहम् अनुभवकथनं वक्तुं ततः पूर्वं संस्कृतगीतं प्रस्तौतुं सरोजबाला महोदयां निवेदयामि। कृपया सरोजबाला महोदया संस्कृतगीतं प्रस्तौतु इति। सर्वेभ्यो नमो नमः। शूरा वयं धीरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। शूरा वयं धीरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। दृढमानसा गतलालसा प्रिय साहसा सततं जनसेविका अति भावुका शुभचिंतिका नियतं धन कामना सुख वासना न च वंचना हृदये
ऊर्जस्वला वर्चस्वला अतिनिश्चला विजयी गतिभीतियो धृतनीतियो दृढशक्तियो निखिला यामो वयम् समराङ्गणम् विजयार्थिनो बाला जगदीश ही परमेश ही सकलेश ही भगवन जय मंगलम परमोज्वलम् नो देहि परमात्मनम् शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। धन्यवादः महोदय। शोभनं सम्यक् प्रकारेण भवती गीतं श्रावितवती। शूरा वयं वीरा वयं, सत्यमेतत्। वयं भारतीयाः तु आरम्भकालात् एव शूराः स्मः। संस्कृतं पठित्वा तु वयम् इतोपि शूरवीरताविषये महाभारते रामायणे च पठितवन्तः। अग्रिमे क्रमे अहम् अधिकं न उक्त्वा अहम् अग्रिमे एकम् अनुभवकथनं वक्तुं शिवाजी महोदयं निवेदयामि यत् स्वस्य अनुभवकथनं संक्षेपेण शीघ्रं प्रस्तौतु इति। शिवाजी महोदयः। नमः सभायै सभापतिभ्यश्च। अहमस्मि शिवा। अहं सीतापुर जनपदस्य हरिग्रामतः अत्र उपस्थिता अस्मि। सम्प्रति अहम् अस्य बौद्धिकसत्रे अस्य संस्कृत सम्भाषणस्य प्रथमस्तरकक्षायाः स्वानुभवं वदामि। किन्तु पूर्वम् अहं प्रधानमन्त्री महोदयस्य तथा च उत्तरप्रदेश संस्कृत संस्थानस्य धन्यवादं ज्ञापयामि। कारणं यत् अस्ति, संस्कृत संस्थान संस्कृत भाषायाः कृते प्रचारार्थं प्रसारार्थम् अग्रसरः अस्ति। प्रतिमासे बहवः प्रतियोगिताः आयोजयन्ति। सम्भाषणस्य निःशुल्ककक्षाः अपि प्रचालयन्ति। तस्य कारणे ये के जनाः सन्ति संस्कृतज्ञानस्य सम्भाषणस्य ज्ञानस्य प्रति लालायिताः, ते कर्तुं शक्नुवन्ति। ते ज्ञानं प्राप्त्वा संस्कृतभाषायां सम्भाषणम् अपि कुर्वन्ति स्म, तथा च स्वव्यवहारेऽपि परिष्कारं कुर्वन्ति स्म। अत्र न केवलम् उत्तरप्रदेशस्य जनाः कक्षासु लाभं प्राप्नुवन्ति, अपि तु विदेशानां जनाः अपि लाभं प्राप्त्वा प्रमुदिताः भवन्ति। प्रारम्भे अहं संस्कृतभाषायां सम्भाषणे असमर्था आसम्, किन्तु अधुना किञ्चित् वदितुं शक्नोमि। अतः संस्कृतभाषायाः ज्ञानं, सम्भाषणस्य ज्ञानं न केवलं रोजगारस्य कृते, अपि तु चरित्रस्य विकासस्य कृते बहु आवश्यकम्। भविष्ये यदि पुनः कक्षा भविष्यति, अहं पुनः आगम्य ज्ञानं प्राप्स्यामि। अहं पुनश्च संस्कृत संस्थानस्य धन्यवादं ज्ञापयामि। धन्यवादः। धन्यवादाः महोदय शिवा पाण्डे महोदय। भवती सम्यक् प्रकारेण स्वस्य अनुभवम् उक्तवती। अधुना अहं श्वेताकुमारीम् प्रशिक्षुरूपेण अस्ति श्वेताकुमारी महोदया, इयं झारखण्डतः महोदया अस्ति। महोदयां निवेदयामि कृपया स्वस्य अनुभवकथनं प्रस्तौतु इति। नमो नमः सर्वेभ्यः।
मम नाम श्वेता कुमारी अस्ति। अहं झारखण्डस्य बोकारो जनपदात् अस्मि। अहं काशी हिन्दू विश्वविद्यालयस्य संस्कृतविभागे तृतीयवर्षे पठामि। तत्र तु केवलं पठनपाठनस्य सुविधा अस्ति, सम्भाषणं न अस्ति। तदा एकवारम् अहं उत्तरप्रदेश संस्कृत संस्थानस्य विषये ज्ञातवती, प्रवेशम् अपि कृतवती। अहं उत्तरप्रदेश संस्कृत संस्थानस्य संस्कृतस्य संस्थान योजना संस्कृतस्य वातावरणं दातुं निर्मातुं च धन्यवादं करोमि। उत्तरप्रदेश संस्कृत संस्थाने इयं योजना सम्यक् प्रकारेण सञ्चालिता, यः कोऽपि गृहं भूत्वा अपि कर्तुं शक्नोति। गृहे भवतु बहिः भवतु यदा कदापि कर्तुं शक्नोति। अहं चिन्तयामि अयं तु अस्माकं सौभाग्यम् एव अस्ति यत् अस्माकं जन्म भारतदेशे अभवत्। ततोपि अस्माकं इदं परं सौभाग्यम् अस्ति यत् अनया योजनया संस्कृतस्य सम्भाषणस्य अवसरं प्राप्तवन्तः। अहं तु गोपालकृष्ण महोदयाय अपि धन्यवादं करोमि, यथा सः पाठयति ऑनलाइन कक्षायाम् इति मया कदापि न अनुभूतं यत् इयं ऑनलाइन कक्षा अस्ति। शोभनं का ऊर्जा अस्ति। अतोऽहं चिन्तयामि प्रायः तु जनाः संस्कृतं चिन्वन्ति, किन्तु अत्र तु संस्कृतं स्वयमेव गोपालकृष्ण महोदयम् अचिनोत्। धन्यवादः, नमो नमः। धन्यवादाः श्वेता महोदय। इदानीम् अस्माकं कालः समागतः, यस्मात् वयम् अत्र समागताः स्मः। बहुकालात् प्रतीक्षारताः अस्माकं अतिथिमहोदयानाम् उद्बोधनस्य। अस्माकं ये मुख्यवक्तारः सन्ति अद्यतन ते श्रीमन्तः कुशाग्रनिकेतमहोदयाः। एते महोदयाः न्यूयार्क इति अमेरिकादेशस्थ न्यूयार्क सिटी अस्ति, तत्रैव नाम प्रबन्धनविशेषज्ञरूपेण कार्यरताः। अर्थशास्त्रे अपि महोदयानां रुचिः अपि अस्ति, अभिरुचिः ज्ञानमपि अस्ति। महोदयाः सम्यक् कवयः सन्ति। शीघ्रमेव महोदयानां यथा अहम् उक्तवान् श्रीकृष्णनीतिसार तथा च इतोपि एकं ग्रन्थं काव्यग्रन्थं समागच्छति। महोदयान् निवेदयामि कृपया स्व आशीर्वचनम् अस्मान् प्रदाय अनुगृह्णन्तु इति। श्रीमन्तः कुशाग्रनिकेतमहोदयाः। धन्यवादः, नमो नमः। सर्वेभ्यः समागतेभ्यः श्रोतृभ्यः विद्वद्भ्यः छात्रेभ्यश्च आदरम् अभिनन्दनं व्याहरामि। अत्र श्रीकृष्णनीतिसारम् इति विषयमधिकृत्य संक्षेपेण किमपि वक्तुमुत्सहे। वस्तुतो भारतीय संस्कृतवाङ्मये नीतिशास्त्रस्य विशिष्टं स्थानं वर्तते इति वयं सर्वे जानीमः। नीतिशास्त्रेषु शुक्रनीतिः, विदुरनीतिः, चाणक्यनीतिः, भीष्मनीतिः, कामन्दकीयनीतिः इत्यादयो ग्रन्थाः प्रसिद्धाः एव वर्तन्ते। तेषु केचन ग्रन्थाः स्वतन्त्ररूपेण विद्यमानाः, केचन च अन्येषु इतिहासपुराणादिग्रन्थेषु लब्धाः। सर्वे विद्वांसो वदन्ति यद् अस्माभिः श्रीकृष्णेन प्रदर्शितो मार्गः अनुसर्तव्यः। सर्वे एवमेव वदन्ति, यथा श्रीकृष्णः आचरितवान् तथैव अस्माभिः आचरणीयम्। तत्र सहजः प्रश्नः समुदेति, को नाम तन्मार्गः, का च भगवता श्रीकृष्णेन उपदिष्टा नीतिः। एवं चिन्तयित्वा मया महाभारतं पूर्णतः आलोड्य भगवतः श्रीकृष्णस्य 11 नीतिविषयोपदेशाः 300 श्लोकाश्च संगृहीताः। तस्मात् एकस्य श्रीकृष्णनीतिः इति नामधेयस्य पुस्तकस्य कल्पना सञ्जाता। तत्पुस्तकं सम्प्रति प्रकाशनाधीनम् अस्ति। अस्माभिः बहुधा श्रुतम् एकं वचनं, यतो धर्मस्ततः कृष्णो यतः कृष्णस्ततो जयः। यतो धर्मस्ततः कृष्णो यतः कृष्णस्ततो जयः। तथैव एकम् अपरमपि वर्तते, यतः कृष्णस्ततो धर्मो यतो धर्मस्ततो जयः।
वचनद्वयमिदं महाभारतेषु स्थाने स्थाने श्रूयते। यथा यदा उद्योगपर्वणि उभयपक्षयोर्दूतानां गमनागमनं सञ्जातं तदा विदुरेण धृतराष्ट्रः राजा धृतराष्ट्रः समुपदिष्टः यत् पाण्डवैः साकं सन्धिर्विधेयः। तत्रापि यतो धर्मस्ततो ततो कृष्ण यतः कृष्णस्ततो जय इति निगदितं बुद्धिमता विदुरेण। तथैव सञ्जयेनापि भीष्मपर्वणि युद्धारम्भे राजा धृतराष्ट्रः सूचितः यत्र धर्मो द्युतिः कान्तिर्यत्तरि श्रीस्तथा मतिः यतो धर्मस्ततः कृष्णो यतः कृष्णस्ततो जयः। तथैव द्रोणेन भीष्मेण महर्षि वेदव्यासेन सर्वै मनीषिभिर्महाभारतकथायां वाक्यद्वयमिदं पौनः पुण्येन उक्तम्। अन्येष्वपि ग्रन्थेषु जयस्तु पाण्डुपुत्राणां येषां पक्षे जनार्दनः इत्यपि आकर्ण्यते। एवं सर्वं विचिन्त्य अस्य पुस्तकस्य रचना सञ्जाता। यद्यपि भगवतः श्रीकृष्णस्य साहाय्यमात्रेण पाण्डवानां जयो निश्चितो जातः तथापि तत्र कारणं तु श्रीकृष्णस्य नीतिरेव इति मम मतिः। वयं जानीमः यत् महाभारते श्रीभगवता कृष्णेन धर्मक्षेत्रे कुरुक्षेत्रे किं कर्तव्यविमूढाय अर्जुनाय गीतोपनिषदः मोक्षशास्त्रस्य उपदेशः समुपस्थापितः, किन्तु तत्र अध्यात्मज्ञानस्य प्राधान्यं मन्ये। अध्यात्मविषय ज्ञानं तत्र प्रधानम् एव जातं। यथा दृश्यते लिखितं श्रीमद्भगवद्गीतायामपि इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। अत्र शब्दद्वयं वर्तते, ब्रह्मविद्या योगशास्त्रं च। किन्तु भगवतः श्रीकृष्णस्य उपदेशः अन्यत्रापि महाभारते लभ्यन्ते। तत्सदृशो राजनीतिज्ञो वस्तुतो सम्पूर्णे महाभारते अन्यः कोऽपि नास्ति। शान्तिदौत्यकार्ये स्यात्, पाण्डवानाम् अन्तः कलह निवारणे स्यात्, पाण्डवानां समये समये आपत्समये प्रबोधने स्यात्, युद्धस्य उद्योगे स्यात्, भगवतः श्रीकृष्णस्य कल्याणमयी वाणी नित्यमेव अमृतपयस्विनीव निस्सरति। यथा भीमेनापि उक्तं जरासन्धवध प्रसंगे कृष्णे नयो मयि बलं जयः पार्थे धनञ्जय। कृष्णे नयो कृष्णे नीतिः, मयि बलं मयि शक्ति, भीमे शक्ति, पार्थे धनञ्जये च जयः विजयः इति वर्तते। अतः सर्वेषु नीतिकारेषु श्रीकृष्णस्य स्थानम् एकं विशिष्टं स्थानं वर्तते। यतोहि स न केवलं धर्मज्ञः आसीत्, धर्मस्य तत्त्वं स जानाति स्म, अपि तु स धर्मसंस्थापकश्च आसीत्। यथा तेनैव भगवद्गीतायां प्रोक्तं, सम्यक् प्रोक्तं, परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। अतः समयाभावात् अद्य कानिचन भगवतः श्रीकृष्णस्य नीतेः उदाहरणानि पश्यामः। यथा राजसूययज्ञसमये छद्मरूपेण श्रीकृष्णः भीमार्जुनसहितः मगधराजस्य जरासन्धस्य नगरे प्रवेशः करणीयः इत्यनुशंसति। अत्र तेन उक्तम्, अद्वारेण रिपोर्गेहं द्वारेण सुहृदो गृहान् प्रविशन्ति नराधीरा द्वाराण्येतानि धर्मतः। अस्य अर्थः वर्तते यत् रिपूणां गृहं तु अद्वारेण प्रवेष्टव्यम्, एवं मित्राणां गृहं तु द्वारेण प्रत्यक्षद्वारेण एव गन्तव्यम्। तथैव द्यूतक्रीडानन्तरं यदा पाण्डवाः वनं प्रयाता
तदा अपि तत्र समागत्य द्यूतं निन्दयन् किमपि उक्तवान् यत् वीरसेनसुतो यैस्तु राज्यात् भ्रंशितः पुरा अतर्कितविनाशश्च देवनेन विशाम्पते। हे विशाम्पते, हे युधिष्ठिर, यथा वीरसेनसुतः राजा नलः पूर्वकाले द्यूतकारणात् राज्यात् च्युतः आसीत्, तथैव सम्प्रति भवान् अपि द्यूतव्यसनेन राज्यात् प्रभंसितः। पुनश्च स कथयति राज्ञां दोषचतुष्टयं वर्तते। त्रयोक्षा मृगयापानमेतत् कामसमुत्थितं दुःखं चतुष्टयं प्रोक्तं यैर्नरो भ्रश्यते श्रियः। कामः, द्यूतं, मृगया, मद्यपानं च इति दोषचतुष्टयं मनुष्याणां राज्ञां च। तत्र सर्वत्र वक्तव्यं मन्यन्ते शास्त्रकोविदः, विशेषतश्च वक्तव्यं द्यूते पश्यन्ति तद्विधः। तेषु अपि द्यूतं तु विशेषतः निन्दनीयः, यतः हि एकाः द्रव्यनाशोऽत्र ध्रुवं व्यसनमेव च अभुक्तनाशश्च चार्थानां वाक्पारुष्यं च केवलम् एतच्चान्यच्च कौरव्य प्रसङ्गिकटुकोदयं द्यूते ब्रूयां महाबाहो समासाद्याम्बिकासुतम्। यतो हि द्यूतेन एकवारमेव सर्वत्र नश्यति इति तस्याभिप्रायः। पुनश्च यदा दुर्योधनस्य दूतो भूत्वा राजसारथिः सञ्जयो विराटनगरम् आगतः, तदा अपि श्रीकृष्णः किमपि उक्तवान्, तमुपलक्ष्य किमपि उक्तवान्। युद्धस्य मूलकारणं च तेन तत्समये व्याख्यातम्। अहं तं श्लोकमपि अत्र पठामि। यदा गृध्येत् परभूतो निशंसो विधिप्रकोपात् बलमाददानः, ततो राज्ञां भविता युद्धमेतत् तत्र जातं वर्मशस्त्रं धनुश्च। इन्द्रेणैतद्दस्युवधाय कर्म उत्पादितं वर्मशस्त्रं धनुश्च। तस्य अभिप्रायः वर्तते, यदा यदा राज्ञां मनसि परेषां धनेषु लोभः, परेषां धनेषु लोभः जायते, तदा तदा युद्धस्य अवसरः सम्प्राप्तः। पुनश्च तेन उक्तं दुर्योधनस्य युधिष्ठिरस्य च किमपि वैशिष्ट्यं वर्तते इति तेन अधिकृत्य किमपि उक्तम्। अत्र मया पठितं, सुयोधनो मन्युमयो महाद्रुमः स्कन्दः कर्णः शकुनिस्तस्य शाखाः दुःशासनः पुष्पफले समृद्धे मूलं राजा धृतराष्ट्रो मनीषी। यतः हि दुर्योधनः एकः मन्युमयो महाद्रुमः, एकः क्रोधमयो महाद्रुमः वर्तते। तस्य स्कन्दः नाम कर्णः, अंगराजः कर्णः, तस्य स्तम्भः अथवा स्कन्दः अस्ति। शकुनिस्तस्य शाखाः, तस्य शाखा शकुनि, गन्धारराज शकुनि वर्तते। दुःशासनः पुष्पफले समृद्धे, दुःशासनः नाम तस्य फलम्, किन्तु तस्य मूलं राजा धृतराष्ट्रो मनीषी। तस्य मूलम् अमनीषी, अबुद्धिमान् राजा धृतराष्ट्र एव अस्ति। यतः हि तस्य पुत्रस्नेहात् इदं सर्वमपि अनुचितं करणीयम् इति चिन्तितम्। तादृशः युधिष्ठिरः नास्ति। युधिष्ठिरो धर्ममयो महाद्रुमः स्कन्दोऽर्जुनो भीमसेनोऽस्य शाखा माद्रीपुत्रो पुष्पफले समृद्धे मूलं त्वं ब्रह्म च ब्राह्मणाश्च। युधिष्ठिरः एकः धर्ममयः महाद्रुमः, महावृक्षः वर्तते। तस्य स्कन्दः नाम अर्जुनः, भीमसेनः तस्य शाखा अस्ति। माद्रीपुत्रो नकुलसहदेवो तस्य पुष्पफले, पुष्पं च फलं च समृद्धे मूलं त्वं ब्रह्म च ब्राह्मणाश्च। एवं तस्य मूलं ब्रह्म, अहं कृष्ण, एवं ब्राह्मणा विप्राश्च
वर्तन्ते। एवं विधानि अनेकानि उदाहरणानि वर्तन्ते। अत्र द्वित्राणि मया प्रस्तूयन्ते। पुनश्च यदा युद्धस्य कालः समुपागतः तदा अपि श्रीकृष्णेन युद्धस्य उद्योगसमये च पाण्डवानां युद्धदृढतायाः युद्धस्य निश्चयस्य परीक्षणमपि कृतवान् भगवान् वासुदेवः। तत्रापि तेन किमपि सूक्तं व्याहृतं। एवं न हि कार्पण्यमास्थाय शक्या वृत्तिर्युधिष्ठिर विक्रमस्व महाबाहो जहि शत्रून् परन्तप। कार्पण्यम् इति आस्थाय कस्यापि वृत्तिर्न भवितुं शक्यते। कृपणता कस्यापि वृत्तेः कारणं न संभवितुं शक्यते। अतः एव स्वावलम्बनं बाहुबलस्य च प्रयोगः करणीयः। पुनश्च तेषां सर्वेषां मनसः चञ्चलतामधिकृत्य अपि भगवता श्रीकृष्णेन उक्तम्। अत्र अपि तत् सुन्दरं पद्यं पठामि। अनित्यं किल मर्त्यस्य पार्थ चित्तं चलाचलं वातवेग प्रचलिता अष्ठीला शाल्मलेरिव। यथा शाल्मली वृक्षस्य अष्ठीला अर्थात् गुठली इति हिन्द्या वयं कथयामः। तादृशं मनुष्याणां मनोऽपि चञ्चलं वर्तते। यत् विविधानां गुणानां संयोगात् तस्य चञ्चलता जायते। ततः भगवान् कृष्णः कौरवाणां सभामुपेत्य दौत्यकर्म सम्पादितवान्, यथा सर्वे वयं जानीमः। तत्रापि भगवतस्तु केचन प्रसिद्धाः श्लोकाः सन्ति। अत्र मया उपस्थापनीयः। वदति यत्र धर्मो यधर्मेण सत्यं यत्रानितेन च हन्यते प्रेक्षमाणानां हतास्तत्र सभासद इति बहु प्रसिद्धः श्लोकः अस्ति। अस्य हिन्द्यानुवादः अपि प्रसिद्धः। धर्मज्ञों की सभा में जब हो अधर्म का रंग डूबेगी यह शराबी सब सभासदों के संग। तदनन्तरं विद्धो धर्मो यधर्मेण सभां यत्र प्रपद्यते न चास्य शल्यं कृन्तन्ति विद्धास्तत्र सभासदः। यस्यां सभायां सभासदः अधर्मस्य पक्षं गृहीतवन्तः तस्याः सभायाः सर्वे ते सभासदः अपि कालपाशवशं गता इत्येव अस्माभिः मन्तव्यम्। धर्मार्थयुक्ता लोकेऽस्मिन् प्रवृत्तिर्लक्ष्यते सताम् असतां विपरीता तु लक्ष्यते भरतर्षभ। एवं विधं सतां सज्जनानां समूहेन नाचरणीयम् इति तस्याशयः। तत्रापि एकमपरमपि प्रसिद्धं पद्यं वर्तते, यथा अस्माभिः सर्वत्र श्रूयते। त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत्, ग्रामं जनपदस्यार्थे आत्मार्थे पृथिवीं त्यजेत् इति श्रीकृष्णस्य धृतराष्ट्रं प्रति वचनं वर्तते। यत् दुर्योधनं त्यक्त्वा यदि सम्पूर्णस्य कुरुकुलस्य कल्याणं भविष्यति तदा तथैव आचरणीयम् इति तस्याशयः। युद्धकालेऽपि सत्यासत्यनिर्णये भगवतः श्रीकृष्णस्य उपदेशाः विलक्षणाः दृश्यन्ते। अत्र तस्यापि पाठं करिष्यामि। यथा हि आततायिनम् उपलक्ष्य तेन साकं कीदृशः व्यवहारः करणीयः इति तेन उक्तम्। ज्यायां समपि चेद्वृद्धं गुणैरपि समन्वितम् आततायिनमायान्तं हन्याद्घातकमात्मनः। यदा यदा युद्धे आततायिनः हन्तुकामः समागच्छन्ति तदा तेषां वयः, तेषां वृद्धता, तेषां
गुणेश्वरता इत्यादि न चिन्तनीया। तेन साकं युद्धं शस्त्रैः सह तेन साकं युद्धमेव करणीयः इति तस्य आशयः। शाश्वतोऽयं स्थितः धर्मः क्षत्रियाणां धनञ्जय योद्धव्यं रक्षितव्यं च यष्टव्यं चानुसूयुभिः। पुनश्च तत्र किमपि सत्यासत्यनिर्णयः वर्तते एकस्मिन् स्थाने। सत्यस्य वचनं साधु न सत्याद्विद्यते परं तत्त्वेनैव सुदुर्गेयं पश्य सत्यमनुष्ठितम्। यथा अस्य अभिप्रायः वर्तते, सत्यस्य वचनं सर्वथा साधु अस्ति, तथापि किमपि कस्मादपि कारणात् कदाचन असत्यमपि वक्तव्यम् अस्ति। भवेत् वक्तव्यम् अनृतं भवेत्, यत्रानृतं भवेत् सत्यं चाप्यनृतं भवेत्। कस्मादपि कारणात् कदाचित् सत्यमेव असत्यं जायते, असत्यं च सत्यं भविष्यति। तेन कानिचन उदाहरणानि अपि प्रदत्तानि। विवाहकाले रतिसंप्रयोगे प्राणात्यये सर्वधनापहारे विप्रस्य चार्थे यनितं वदेत पञ्चानृतान्याहुरपातकानि। विवाहकाले रतिसंप्रयोगे प्राणात्यये यदा अस्माकं प्राणस्येव हानिर्भविष्यति तदा प्राणरक्षार्थम् असत्यस्यापि आचरणं करणीयम् इति भगवतः आशयः। सर्वस्वस्यापहारे तु वक्तव्यम् अनृतं भवेत्, यत्रानृतं भवेत् सत्यं चाप्यनृतं भवेत्। यदा अस्माकं सर्वस्यापहारस्य समयः समुपागतः तदा अपि असत्यमेव वक्तव्यं प्राणरक्षार्थम् अथवा सर्वस्वरक्षार्थम्। अन्ततः कुरुक्षेत्रयुद्धानन्तरं यदा राजा युधिष्ठिरः विजयी जातः तथापि शोकाकुलो भूत्वा राज्यं त्यक्तुं समुद्यतः, तथा अपि श्रीकृष्णस्य वचनानि ध्यातव्यानि। अतीव मनसा शोकः क्रियमाणो जनाधिपः संतापे अतिशयितस्य पूर्वप्रेतान् पितामहान्। यदा यदा मनुष्यः अतीव शोकं करोति तदा तदा स्वस्य पूर्वप्रेतान् पितामहान् अपि संतापयति इति तस्याशयः। पुनश्च तेन निगदितं यत् महाभारतस्य भौतिकयुद्धानन्तरम् अधुना एकं मानसिकयुद्धस्य अवसरः समुपागतः। यच्च ते द्रोणभीष्माभ्यां युद्धमासीदरिन्दम मनसैकेन योद्धव्यं तत्ते युद्धमुपस्थितम्। भौतिकयुद्धानन्तरम् आन्तरिकयुद्धस्य कालः आगच्छति इति तस्य आशयः। तस्मात् अभ्युपगन्तव्यं युद्धाय भरतर्षभ परमव्यक्तरूपस्य पारं युक्त्या स्वकर्मभिः, यत्र नैव शरैः कार्यं न भृत्यैर्न च बन्धुभिः आत्मनैकेन योद्धव्यं तत्ते युद्धमुपस्थितम्। तस्मिन् मानसिकयुद्धे शरैः बाणैः न किमपि कार्यं, न च भृत्यैः न च सहायकैः। तत्र युद्धे आत्मना एव मनुष्यै योद्धव्यम् इति तस्य आश्रयः। तस्मिन् निर्जिते युद्धे कामवस्थां गमिष्यति, एतज्ज्ञात्वा तु कौन्तेय कृतकृत्यो भविष्यसि। भौतिकयुद्धापेक्षया मानसिकयुद्धम् अतीव महत्वपूर्णं वर्तते। तस्मिन् युद्धे यदि भवान् विजितः स्यात् तदा भवतः का गतिः भविष्यति इति अहं न जानामि इति
इति तेन तेन तत्र तत्र उक्तम्। अत्रैव एतादृशाय युद्धाय पुनरपि कृतनिश्चयो भव इत्यर्थः। अत्रैव एका कामगीता प्रसिद्धा, यत्र कामदेवो वदति यत् केनापि उपायेन कोऽपि जनः मां जेतुं न शक्नोति, अतः तत् कामस्य परिमार्जनं सत्कार्येषु नियोजनं च करणीयम्। तस्य कामगीतायाः केचन श्लोकाः अत्र। अथ गाता कामगीता कीर्तयन्ति पुराविद, शृणु संकीर्त्यमानास्ता अखिलेन युधिष्ठिर। यो मां प्रयतते हन्तुं ज्ञात्वा प्रहरणे बलं, तस्य तस्मिन् प्रहरणे पुनः प्रादुर्भवाम्यहम्। कामदेव वदति यदि यो मां केनापि उपायेन हन्तुं समुद्यत अस्ति, तस्य तस्मिन् उपाये अपि अहं प्रविष्टो भूत्वा तस्य सर्वाणि यत्नानि व्यर्थानि करिष्यामि इति तस्य आश्रयः। अतः कामस्य परिमार्जनम् अथवा तस्य सत्कार्येषु नियोजनम् इति करणीयम्। एवं विधानि अनेकानि उदाहरणानि वर्तन्ते। समयाभावात् अत्र सर्वं न पठिष्यामि। सर्वम् एतादृशं समाहृत्य एकेन पुस्तकेन शीघ्रमेव प्रकाशिष्यते इति मम आशयः। यथा सञ्जयेन निगदितं श्रीमद्भगवद्गीतायां यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः, तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम इत्येव अस्माभिः ध्यातव्यम्। अन्ते च एकं मङ्गलपद्यम् अत्र पठामि। भगवतः श्रीकृष्णस्य महाभारते सम्पूर्णवृत्तान्तं संक्षेपरूपेण अस्मिन् पदे प्रस्तूयते मया। विश्वं मोदयते यदूं सुखयते गोपीः समाश्लिष्यते, विश्वं मोदयते यदूं सुखयते गोपीः समाश्लिष्यते, कंसं ध्वंसयते रमां रमयते द्वारावतीं बिभ्रते, कंसं ध्वंसयते रमां रमयते रुक्मिणीं रमयते, द्वारावतीं द्वारकां बिभ्रते पालयते, दौत्यं पालयते रणं रणयते, स्वात्मानमातन्वते, पार्थान् बोधयते दशोद्यमकृते, कृष्णाय तुभ्यं नमः इत्येवम् अत्रैव विरमामि। धन्यवादः। धन्यवादाः अग्रजकल्पाः श्रीमन्तः कुशाग्रनिकेतमहोदयाः। बहु सम्यक् प्रकारेण भवन्तः श्रीकृष्णनीतिसारविषये अस्मान् बोधितवन्तः, वयम् अनुगृहीताः। श्रीकृष्णनीतिविषये तु बहु किमपि लिखितमस्ति रामायणे, किञ्चिदेव स्वल्पमेव अस्ति, किन्तु वर्णनं न क्षम्यतां रामायणे न महाभारते नाम सम्यक् प्रकारेण भगवता श्रीकृष्णेन भीष्मपर्वणि तत् श्रीमद्भगवद्गीता विश्वप्रसिद्धे अस्ति। तत्र यः कोऽपि महाभारतं जानाति वा न जानाति, किन्तु श्रीमद्भगवद्गीतां तु जानाति एव। प्रायशः वैदेशिकाः अपि बहवः पठन्ति। तु महोदयानां तत्र तस्मिन् श्रीकृष्णनीतिसारविषये एकं पुस्तकम् आगच्छति, तु तस्मिन् सम्यक् प्रकारेण महोदयाः इदानीमपि बोधितवन्तः। तथा च नाम उक्तिः अपि अस्ति, न खलु वयसः तेजसो हेतुः। तु महोदयाः तादृशाः एव, यत् सम्यक् प्रकारेण तादृशा नाम वयोवृद्धाः तु न सन्ति, किन्तु महोदयाः ज्ञानवृद्धाः। उक्तमपि अस्ति सम्भवतः श्रीमद्भागवत महापुराणे यत् धनवृद्धाः बलवृद्धाः आयुवृद्धास्तथैव च ते सर्वे ज्ञानवृद्धस्य किङ्कराः शिष्यकिङ्कराः। ते सर्वे ज्ञानवृद्धाः ये सन्ति तेषां धनवृद्धाः भवतु इत्युक्ते धनवान् भवतु, बलवान् भवतु, अथवा शक्तिमान् भवतु, अथवा धनवृद्धाः बलवृद्धाः आयुवृद्धाः तथैव च। आयुवृद्धाः इत्युक्ते वयसा ये वृद्धाः सन्ति तेपि भवन्तु, किन्तु ये ज्ञानिनः सन्ति तेषां ते अन्ये शिष्याः सन्ति। तो तादृशाः ते महोदयाः अस्मान् सम्यक् प्रकारेण उद्बोधितवन्तः। अतः अहम् एतस्मै महोदयाय धन्यवादं वितनोमि।
इदानीं सम्प्रति धन्यवादज्ञापनाय कालः समागतः अस्ति। तर्हि अत्र अस्माकं प्रशिक्षिका महोदया अस्ति पूजा वाजपेयी महोदया। पूजा वाजपेयी महोदयां निवेदयामि यत् कृपया धन्यवादज्ञापनं शान्तिमन्त्रं च करोतु इति। पूजा वाजपेयी महोदया। धन्यवादः। मम ध्वनिः आमाम् आगच्छति। अस्तु। आदौ अस्यां सभायाम् आभासिकरूपेण समुपस्थित ज्येष्ठान् प्रशिक्षुजनान् नमस्कृत्य धन्यवाद आभारं ज्ञापनं च करोमि। मदीयम् अत्यन्तं सौभाग्यं यत् आभारं वक्तुं सञ्चालकेन अहम् आदिष्टः। सर्वप्रथमम् अस्याः सभायाः गौरववर्धिभ्यः अस्माकं मार्गदर्शनं कृतवद्भ्यः आदरणीयेभ्यः कुशाग्र अनिकेत महोदयेभ्यः धन्यवादान् आभारं च वितनोमि। ये स्वीयं बहुमूल्यं समयम् अस्मभ्यं दत्तवन्तः। भूरिशः तन्निमित्तं धन्यवादाः। अस्मिन्नेव क्रमे उपस्थिताः सन्ति येषां सान्निध्ये उत्तरप्रदेश संस्कृत संस्थान तथा एषा संस्कृत संभाषण योजना एवं भूता वयं सर्वेपि महोदयानां सान्निध्यं सम्प्राप्य गद्गदा सम्पूरिता च। अतः सुदिष्टमिश्र महोदयेभ्यः धन्यवादान् च तथा च कार्तज्ञं प्रकटयामि। तथा च अस्मभ्यं सर्वदेव सततं निरन्तरं येषां संयोजने तथा मार्गदर्शनं लभ्यते तादृशाः योग्याः कुशलसमन्वयकाः श्रीमन्तः धीरज मैथाणी महोदयाः, दिव्यरञ्जन महोदयाः, राधा महोदयायाः अहं धन्यवादम् आभारं च वच्मि। पुनश्च अस्माकं प्रशिक्षकमित्रेभ्यः गोपाल महोदयेभ्यः तथा च दिवाकर मिश्र महोदयेभ्यः अपि निज आभारं प्रकटयामि। पुनश्च अत्र यावत् धैर्यपूर्वकं संस्कृत ज्ञानपिपाशवाः प्रशिक्षुबान्धवाः समुपस्थिताः सन्ति तेभ्यः सर्वेभ्यः अपि अहं धन्यवादं ददामि। पुनश्च एकवारं धन्यवादः। वदतु संस्कृतं, जयतु भारतम्। इदानीं शान्तिमन्त्रः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः।